गणेशमहिमास्तोत्रम् अनिर्वाच्यं रूपं स्तवननिकरो यत्र गलितस्तथा वक्षे स्तोत्रं प्रथमपुरुषयात्र महतः यतो जातं विश्वं स्थितमपि सदा यत्र विलयः स कीदृग्रीर्वाणः सुनिगमनुतः श्रीगणपतिः गणेशं गानेशाः शिवमिति च शैवाश्च विबुधा रविं सौरा विष्णुं प्रथमपुरुषं विष्णुभजकाः वदन्त्येके शाक्ता जगदुदयमूलां परिशिवां न जाने किं तस्मै नम इति परं ब्रह्म सकलं ततेशं योगज्ञा गणपतिमिमं कर्म निखिलं समीमांसां वेदान्तिन इति परं ब्रह्म सकलम् अजां साङ्ख्यो ब्रूते सकलगुणरूपां च सततं प्रकर्तारं न्यायस्त्वत जगति बौद्धादियमिति कथं ज्ञेयो बुद्धेः परतरयं ब्राह्मसरनिर्यता धीर्यस्य स्यात् स च तदनुरुणो गणपतिः महाकृत्यं तस्य स्वयमपि महान् सूक्ष्ममनवद् ध्वनिज्योतिर्बिन्दुर्गगनसदृशः किं च सदसत् अनेकास्योपाराक्षि करचरणोऽनन्तहृदयस्तथा नानारूपो विविधवदनः श्रीगणपतिः अनन्ताज्ञः शक्त्या विविधगुणकर्मैकसमये त्वसङ्ख्यातानान्तबिमितफलदोनेकविषये न यस्यान्तो मध्यो न च भवति चादिः सुमहत्तामलिप्तः कृत्वेतं सकलमपि सम्पत् स च पृथक् स्मृतः संस्मतॄणां सकलहृदयस्थः प्रियकरो नमस्तस्मै देवाय सकलसुरवन्दाय महते गणेशाद्यं बीजं दहनवनिता पल्लवयुतं मुनश्चैकार्णोऽयं प्रणवसहितो भीष्टफलदं सुबिन्दुश्चागाद्याङ्गणक ऋषिछन्दोस्य च निःसृत् स देवः प्राग्बीजं विददपि च शक्तिर्जपकृतां गकारो हेरम्बः सुगण इति पुनिर्गुणमयो विदाप्येको जातः प्रकृतिपुरुषो ब्रह्म हि गणः सचेषश्चोत्पत्तिस्थितिलयकरोऽयं प्रथमको यतो भूतं भव्यं भवति पतिरीशो गणपतिः गकारः कण्ठोर्ध्वं गजमुखसमो मर्त्यसदृशो नकारः कण्ठाद्यो जठरसदृशाकर इति च अधो भागः कट्यां चरणयति हीशोऽस्य च तनु विभातीति तं नाम त्रिभुवनसमं भूर्भुवस्वः गणेशे तित्रणात्मकमपि वरं नाम सुखदं सकृत्प्रोच्चैरुच्चारितामिति नृभिः पावनकरं गणेशस्यैकस्य प्रतिजपकरस्यास्य सुकृतं न विज्ञातो नाम्नः सकलमहिमा कीदृशविधः गणेशेत्याख्यां यः प्रवदति मुहुस्तस्य पुरतः प्रपश्यंस्तद्वक्त्रं स्वयमपि गणस्तिष्ठति तदा स्वरूपस्य ज्ञानं त्वमुख इति नाम्नस्य भवति प्रबोधः सुप्तस्य त्वकिलमिह सामर्थ्यममुना गणेशो विश्वेऽस्मिन् स्थितः च विश्वं गणपतो गणेशो यत्रास्ते धृतिमतिरणेश वर्यमखिलं स्वमुक्तं नामैकं गणपतिपदं मङ्गलमयं तदेकास्यं दृष्टेः सकलविबुधास्येक्षणसमं बहुक्लेशैर्व्याप्तः स्मृत उत गणेशे च हृदये क्षणात् क्लेशान्मुक्तो भवति सहसा त्वभ्रचयवत् वने विद्यारम्भे युधिरुपभये कुत्र गमने प्रवेशे प्राणान्ते गणपतिपदं चाशु विशति गणाध्यक्षो ज्येष्ठः कपिल अपरो मङ्गलनिधिर्दयालु हैरम्बो वरद इति चिन्तामणिरजः वरानीशो दुण्डिर्गजवदननामा शिवसुतो मयूरेशो गौरीतनय इति नामानि पठति महेशोऽयं विष्णुः सकविरविरुन्धुः कमलजः चितिस्योऽहं वह्निः श्वसन इति
त्वद्रिरुदधिः कुजस्तारः शुक्रो गुरुरुडु बुधो गुश्च धनदो यमः पाशो काव्यः शनिरखिलरूपो गणपतिः मुखं वैः पादौ हरिरपि विधाता प्रजननं रविनेत्रे चन्द्रो हृदयमपि कामोऽस्य मदनः करो शक्रः कट्यामणिरुद्धरं भाति दशनं गणेशस्यासन् वै क्रतुमय वपुरैश्चैव सकलम् अनर्ध्यालङ्कारैरुणवसनैर्भूषिततनुः करिन्दास्यः सिंहासनमुपगतो भाति बुधराट् स्थितः स्यात्तन्मध्ये युदितरविबिम्बोपमरुचिः स्थिता सिद्धिर्वामे मतिरितरगा चामरकरा समन्तास्यान् प्रबलमुनिसिद्धाः सुरगणाः प्रशंसन्तीत्यग्रे विविधनुतिभिः साञ्जलिपुटाः बिडोजाद्यैर्ब्रह्मादिभिरनुवृतो भक्तनिकरैर्गणक्रीडामोदप्रमुदविकटाद्यैः सहचरैः वशित्वाद्याष्टाष्टादशदि गकिलाल्लोलमनुवाग् धृतिः पादुः खड्गोज्जनरसबलाः सिद्धयः इमाः सदा पृष्ठे तिष्ठन्त्यानिमिषदृशस्तन्मुखलया गणेशं सेवन्तेत् यतिनिकटसूपायनकराः मृगाङ्गकास्या रम्भा प्रभृतिगणिका यस्य पुरतः सुसङ्गीत कुर्वन्त्यपि कुतुकं गन्धर्वसहिताः मुदुः पारो नात्रेऽप्यनुपमपदे दोर्विगललिता स्थिरं जातं चित्तं चरणमवलोकास्य विमलं हरेणायं ध्याता त्रिपुरमतने चासुरवदे गणेशः पार्वत्या बलिविजयकालेऽपि हरिणा विधात्रा संसृष्टा उरगपतिना क्षोणिधरणे नरैः सिद्धौ मुक्तौ त्रिभुवनजये पुष्पधनुषा अयं सुप्रासादे सुरैव निजानन्दभुवने महान् श्रीमानाद्यो लघुतरगृहे रङ्गसदृशः शिवद्वारे द्वास्तो नृप इव सदा भूपतिगृहे स्थितो भूत्वो मे माङ्के शिशुगणपतिर्लालनपरः अमुष्मिन् सन्तुष्टे गजवदन एवापि विबुधे ततस्ते सन्तुष्टास्त्रिभुवनगताः स्युर्बुधगणाः दयालुर्हैरम्बो न च भवति यस्मिन् च पुरुषै वृथा सर्वं तस्य प्रजननमतः सान्द्रतमसि वरेण्यो भूषुण्डिर्भृगुकुरकुजामुद्गलमुखा ह्यापारास्तद्भक्ता जपहवनपूजास्तुतिपराः गणेशोऽयं भक्तप्रिय इति च सर्वत्र गदितं विभक्तिर्यत्रास्ते स्वयमपि सदा तिष्ठति गणः मृदः काचिद्वातोश्चद विलिखिता वापि दुषदः स्मृता व्याजान्मूर्तिः पतयति बहिर्येन सहसा अशुद्धो द्वाद्रष्टा प्रवदति तथाष्टं गणपतेः श्रुत्वा शुद्धो मर्त्यो भवति दुरितान् विस्मयैति बहिर्द्वारस्योर्ध्वं गजवदनवर्ष्मेन्दनमयं प्रशस्तं वा कृत्वा विविधकुशलैस्तत्र निहितं प्रभावत्तन्मूर्त्या भवति सदनं मङ्गलमयं विलोक्यानन्दस्तां भवति जगतो विस्मय इति स्थिते भाद्रे मासे प्रतिशरदि मध्याह्नसमये मृदो मूर्तिः कृत्वा गणपतितिथौ रुडिसदृशीं समर्चन्त्युत्साहः प्रभवति महान् सर्वसदने विलोक्यानन्दस्मात् प्रभवति नृणां विस्मयेति तथा ह्येकः श्लोको वर्यते महिन्मो गणपतेः कथं स श्लोकेऽस्मिन् स्तुत इति भवेत् सम्प्रपठिते स्मृतं नामस्यैकं सकृदि दमनन्ता ह्यसमं यतो यस्यैकस्य स्तवनसदृशं नान्यदपरं गजवदन विभो यद्वर्णितं वैभवं ते द्विहजनुषि ममेत्तं चारु तद्दर्शयाशु त्वमसि च करुणायाः सागरः कृत्स्नदाता अप्यति तव भृतकोऽहं सर्वदा चिन्तकोऽस्मि सुस्तोत्रं प्रपठतु नित्यमेतदेव स्वानन्दं प्रति गमनेऽप्ययं सुमार्गः सचिन्त्यं स्वमनसि तत्पदारविन्दं स्त्याग्राग्रे स्तवनफलं नतीकरिष्ये गणेशदेवस्य महात्म्यमेतद्यः श्रावयेद्वापि पठेच्छ तस्य क्लेशालयं यान्ति लभेच्छ शीघ्रं श्रीपुत्रविद्यात्र गृहं च मुक्तिम्।